अथैकपञ्चाशः सर्गः। तस्य तद्वचनम् श्रुत्वा विश्वामित्रस्य धीमतः हृष्टरोमा महातेजाः शतानन्दो महातपाः गौतमस्य सुतो ज्येष्ठस्तपसा द्योतितप्रभः रामसन्दर्शनादेव परम् विस्मयमागतः एतौ निषण्णौ सम्प्रेक्ष्य शतानन्दो नृपात्मजौ सुखासीनौ मुनिश्रेष्ठम् विश्वामित्रमथाब्रवीत् अपि ते मुनिशार्दूल मम माता यशस्विनी दर्शिता राजपुत्राय तपो दीर्घमुपागता अपि रामे महातेजा मम माता यशस्विनी वन्यैरुपाहरत्पूजाम् पूजार्हे सर्वदेहिनाम् अपि रामाय कथितम् यद्वृत्तम् तत्पुरातनम् मम मातुर्महातेजो देवेन दुरनुष्ठितम् अपि कौशिकभद्रन्ते गुरुणा मम सङ्गता मम माता मुनिश्रेष्ठ रामसन्दर्शनादितः अपि मे गुरुणा रामः पूजितः कुशिकात्मजा इहागतो महातेजाः पूजाम् प्राप्य महात्मनः अपि शान्तेन मनसा गुरुर्मे कुशिकात्मजा इहागतेन रामेण पूजितेनाभिवादितः तच्छ्रुत्वा वचनम् तस्य विश्वामित्रो महामुनिः प्रत्युवाच शतानन्दम् वाक्यज्ञो वाक्यकोविदम् नातिक्रान्तम् मुनिश्रेष्ठ यत्कर्तव्यम् कृतम् मया सङ्गता मुनिना पत्नी भार्गवेणेव रेणुका तच्छ्रुत्वा वचनम् तस्य विश्वामित्रस्य धीमतः शतानन्दो महातेजा रामम् वचनमब्रवीत् स्वागतम् ते नरश्रेष्ठदिष्ट्या प्राप्तोऽसि राघव विश्वामित्रम् पुरस्कृत्य महर्षिमपराजितम् अचिन्त्यकर्मा तपसा ब्रह्मर्षिरमितप्रभः विश्वामित्रो महातेजा वेद्येनम् परमाम् गतिम् नास्ति धन्यतरो राम त्वत्तोऽन्यो भुवि कश्चन गोप्ता कुशिकपुत्रस्ते येन तप्तम् महत्तपः श्रूयताम् चाभिधास्यामि कौशिकस्य महात्मनः यथा बलम् यथा तत्त्वम् तन्मे निगदतः शृणु राजासीदेश धर्मात्मा दीर्घकालमरिन्दमः धर्मज्ञः कृतविद्यश्च प्रजानाम् च हिते रतः प्रजापतिसुतस्त्वासीत् कुशो नाम महीपतिः कुशस्य पुत्रो बलवान् कुशनाभः सुधार्मिकः कुशनाभसुतस्त्वासीत् गाधिरित्येव विश्रुतः गाधेः पुत्रो महातेजा विश्वामित्रो महामुनिः विश्वामित्रो महातेजाः पालयामास मेदिनीम् बहुवर्षसहस्राणि राजा राज्यमकारयत् कदाचित्तु महातेजा योजयित्वा वरूथिनीम् अक्षौहिणी परिवृतः परिचक्राम मेदिनीम् नगराणि च राष्ट्राणि सरितश्च महागिरीन् आश्रमान् क्रमशो राजा विचरन्नाजगामः वसिष्ठस्याश्रमपदम् नानापुष्पलताद्रुमम् नानामृगगणाकीर्णम् सिद्धचारणसेवितम् देवदानवगन्धर्वैः किन्नरैरुपशोभितम् प्रशान्तहरिणाकीर्णम् द्विजसङ्घनिषेवितम् ब्रह्मर्षिगणसङ्कीर्णम् देवर्षिगणसेवितम् तपश्चरणसंसिद्धैरग्निकल्पैर्महात्मभिः सततम् सङ्कुलम् श्रीमद्ब्रह्मकल्पैर्महात्मभिः अभक्षैर्वायुभक्षैश्च शीर्णपर्णाशनैस्तथा फलमूलाशनैर्दान्तैर्जितदोषैर्जितेन्द्रियैः ऋषिभिर्वालखिल्यैश्च जपहोमपरायणैः अन्यैर्वैखानसैश्चैव समन्तादुपशोभितम् वसिष्ठस्याश्रमपदम् ब्रह्मलोकमिवापरम् ददर्श जयताम् श्रेष्ठो विश्वामित्रो महाबलः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 51 सर्गः।